अथ कुमारी शिवाराधन तत्पराख्यो दशमोध्याय नारद उवाच किं विचार्य बृहद्धाम परम कोपनो मुनि अब्रवीत ऋषिकन्यां तन्मे ब्रूहि तपोनिधे श्रुतो वाच नारदस्य वचः श्रुत्वा प्रोवाच बदरीपतिः दुर्वासो वचनं गुह्यं सर्वेषां हितकृद्विजः श्रीनारायण उवाच शृणु नारद बक्षेऽहं यदुक्तं मुनिना तदा मेधावितनया दुःखमुपदेतुं कृपालुना दुर्वासा उवाच शृणु सुन्दरि बक्ष्यामि गुह्याद् गुह्यतरं महद् आखेयं नैव कस्यापि त्वदर्थं तु विचारितं न विस्तरं कथयिष्यामि समासेन ब्रवीमि ते इतस्तृतीयः सुभगे मासस्तु पुरुषोत्तमः तस्मिन् स्नातो नरस्तीर्थे मुचिते भ्रूणहत्यया एतत्तुल्यो न कोऽप्यन्यः कार्तिकादिषु सुन्दरी सर्वे मासास्तथा पक्षः परमाण्यन्यानि यानि च पुरुषोत्तममासस्य कलां नार्हन्ति षोडशीं साधनानि समस्तानि निगमोक्तानि यानि च मासस्यैतस्य नार्हन्ति कलामपि च षोडशीं द्वादशार्धसहस्राणि गङ्गास्नानेन यत्फलं गोदावरी सकृत्स्नानात् यत्फलं सिंहगे गुरौ तदेव फलमाप्नोति मासे वै पुरुषोत्तमे सकृत्सुस्नानमात्रेण यत्र कुत्रापि सुन्दरी श्रीकृष्णवल्लभो मासो नाम्ना च पुरुषोत्तमः तस्मिन् संसेविते बाले सर्वं भवति वाञ्छितं तस्मान्निसेवया सूतं मासं तं पुरुषोत्तमं मयापि सेवते स्वयं पुरुषोत्तमवन्मुदा एकदा भस्मसात् कर्तु मम्बरीशं क्रुधा मया मुक्ताकृत्या तदा बाले सुनाभं हरिणा ज्वलद मामेव भस्मसात् कर्तुं तदानीं प्रेरितं मयि पुरुषोत्तमव्रता देव तच्चक्रं सन्निवर्तत त्रैलोक्यं भस्मसात् कर्तुं समर्थ तच्च सुन्दरी मया किञ्चित् करं जातं तदा मे विस्मयोः भवतु तस्मात् भजस्व सुभगे श्रीमन्तं पुरुषोत्तमम् इत्युक्त्वा मुनिसार्दूलो विरराम मुनेः सुतां श्रीकृष्ण उवाच दुर्वासो वचनं श्रुत्वा बाला मूढधिया वदद भाविना प्रेरिता राजन्न श्रूया प्रेरिता सती दुर्वाससं मुनिश्रेष्ठं मनसि क्रोधसंयुता बालोवाच न मह्यं रोचते ब्रह्मन् यदुक्तं भवता मुने कथं मघामाघादयो मासा अभि अकिञ्चित् करतां गतः कथं कार्तिकमासं त्वमूनं वदसि तद्वद वैशाखसेवितः किं वा न दास्यति सुखाय सुखामितं सदाशिवादयो देवा फलदाः किं न सेविताः अथवा भूमिमार्तण्डो देवः प्रत्यक्षदर्शनः स किं न दाता कामानां देवी च जगदम्बिका गणेशसेवितः किं वा न संयच्छति कामितं व्यतिपातादिकान् योगान् देवान् सर्वाधिकानपि सर्वानुल्लङ्घ्यवदतस्त्रपा किं ते न जायते अयं तु मलिनो मासः सर्वकर्म विगरहितः असूर्यसङ्क्रमः श्रेष्ठः क्रियते च कथं मुने वेदाहं सर्वदुःखानां पारदं श्रीहरिं परं नान्यं पश्यामि भूदेव चिन्तयन्ति दिवानिशं रामाद्वा जानकी जानहे शङ्करात् पार्वतीपतेः नान्यः कोऽपि महान् देवो यो मे दुःखं व्यपोहति एतान् विहाय विप्रेन्द्रः कथं स्तौषि मलं मुने एवमुक्तिं विप्रपुत्र्यः श्रुत्वा स क्रोधनो मुनिः जाज्वल्यमानो बभूषा क्रोधसं रक्तलोचनः तथापि न ससापैनां मित्रजां कृपयानुतः मूढेयं नैव जानाति हिताहितमपूर्णधीः पुरुषोत्तममाहात्म्यं दुर्गेयं विदुषामपि किमु ताल्पधियां पुंसां कुमारीणां विशेषतः पितृहीना कुमारीयं बाला दुःखाग्निभर्जिता अतिवोग्रतरं शापं मदीयं सहते कथम् इत्येवं कृपया क्रोधं संजहारमनस्थितं स्वस्थो भूत्वा मुनिः प्राह तां बालामतिविह्वलाम् दुर्वासा उवाच अहो बाले न मे कोपो मित्रजे त्वयि कश्चन यत्ते मनसि निर्भागे यथा रुचि तथा कुरु अपरं श्रूयतां बाले भविष्यं किञ्चिदुच्यते पुरुषोत्तममासस्य यत्त्वया नादरः कृतः सर्वथा तत्फलं भावि इह वा परजन्मनि अतः परं गमिष्यामि नरनारायणालयं न च सप्ता मया भीरु मन्मित्रं ते पिता यतः हिताहितं न जानासि बालभावात् शुभाशुभं स्वस्तितेस्तु गमिष्यामि मास्तु कालात्येव मम अशुभं वा शुभं भावि शक्यते लङ्घितुं कथम् श्रीकृष्ण उवाच इत्युदीर्घजगामासु तामसस्तापसो मुनिः
तत्क्षणं निष्प्रभा साभूत पुरुषोत्तम हेलया विमृश्य सुचिरं कालं तत्काल फलदं शिवं आराधयामि देवेशं तपसा पार्वतीपतिम् इति निश्चित्य मनसा मेधावी तनया नृप दुष्करं तत्तपः कर्तुमियेष स्वाश्रमस्थिता सुतौ वाच आर्ष्यै प्रबलमुनिर्वचो विनिन्द्य प्रोद्युक्तान्धकरी पुषे वने वनेश्वे लक्ष्मीशम्बहुलफलप्रदं विहाय सावित्रीपतिमपि तादृशं निरस्य। इति श्रीबृहन्नारदीयपुराणे पुरुषोत्तममहात्म्ये श्रीनारायणनारदसंवादे कुमारी शिवाराधनोद्योगो नाम दशमोऽध्यायः। श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबस्वामृतमेतदेव गोविन्द दामोदर माधवेति।